तमाळवरुणा धर्माधिपाळाग्रह प्रद्युम्नो नळकुबर सुरगज चिन्तामणि कौस्तुभं स्वामी शक्तिधरं तुलङ्गलधरं कुर्वन्तु ते मङ्गलम्। मङ्गलं पुण्डरीकाक्ष मङ्गलं मधुसूदनं माधवो माधवो वाक्य माधवो माधवो हरि स्मरन्ति साधवा नित्यं सर्वकार्येषु माधव सद्य पातकसङ्गति सर्वभाव विनाशिनी सुखदा मोक्षदा गङ्गा गङ्गैव परमी वङावैरिव मातर तस्मा अरङ्गमा बभुवा भोजन यथा जनद्रुपदादिवमुञ्चानं पूतं पवित्रेण भाज्यमापन्तु पाप सम्भवं त्राहितं पुण्डरीकाक्ष सर्वपापो हरो हरि अपवित्रो पवित्रो वा सर्वावस्थं वा जस्मरेत् पुण्डरीकाक्ष स्वभाज्याभ्यन्तरे शुचि। ॐ चन्दनस्य महापुण्यं हरते नित्यं लक्ष्मी वसतु सर्वतः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवान् स्वस्ति न पूषा विश्ववीराः स्वस्ति न चाक्षोरिष्टनेमि स्वस्ति न बृहस्पति ददातु। ॐ सिन्धुरिव प्राग्धरेषु घनासु वातः प्रमुखस्य धारण्य এটা হাততালি মাথায় ভালো। ॐ सिन्धुरिव प्राग्धरेषु घनासु वातः प्रमिय पतयन्ति मां घृतस्य धारा। ब्रह्मा रुचि गायत्री छंद बटु रुद्र देवता बटु मंत्रणे विनियोग त्वं ब्रह्मा त्वं रुद्र त्वं विष्णु प्रजापति त्वमेव भगवन्नाथ बटुदेवो नमस्तु देवं ह्रीं श्रीं ब्रह्मवटुकाय नमः। श्याम पद्माक्षं पीतवाससं कदम्बमालिधवो माधवो वाक्य माधवो माधवो हरि विष्णु नमद्धित्यादि एवं पूर्वोक्त विधि विशेषण विशिष्टायां पुण्याहं पुण्यतीर्थवस्यायां वेलायां श्री वास्तु पूजा संकल्प काले भवन्ति। दुई जन सारा गोटे जगह रख। गंगादीन सर्वतीर्थेभ्यो हाथ दियो। गंगादीन सर्व गंगे च यमुने च बाबा कुरुक्षेत्र गया गंगा प्रभास पुष्कराणि च एतानि वास्तु पूजा संकल्प काले भवन्ति हाथे टेकी धर। सर्वविघ्न विनाशाय नमः। अयोध्या मथुरा अवंतिका पुरी द्वारावतीश्चैव सप्तते मोक्षदायका अविघ्नमस्तु विष्णुमुखी शुक्लांबर धर विष्णु शशिवर्ण चतुर्भुजं सुमते सकलकल्याणं भाग्यं यत्प्रदायते पुरुषं तवयनं नित्य व्रजामि शरणं हरि शङ्खचक्रगदापाणि द्वारिकानिलयाच्युत गोविन्द पुण्डरीकाक्ष रक्ष मां शरणागत विष्णु विष्णुअद्य अद्य चंद्रवासरे अनुराधानक्षेत्रे विचारासौ तितेशि चांद्रमसि तुलारासौ तितेशि भास्करे एवं यथास्थानावस्थितेषु भूम्यादि ग्रह जोग लग्न करण मुहूर्तकांक्षितेषु एवं गुणविधि विशिष्टायां पुण्याहं पुण्यतिथौ यः पृथिव्या जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरुदक्षिणतः महानदी उत्तरतीरे देव ब्राह्मण अग्निसन्निधौ त्वं उत्तर विष नागेश्वर गोत्रस्य श्रीमत् श्रीमान् गणेश्वर दासस्य आवयो दम्पत्योः नागेश्वर गोत्राय अनिमां दासिनां तस्य पूर्वाभीष्ट पूर्वसङ्कल्पित गणेशादि पंचदेव वास्तुपूजा समये गणेशादि पंचदेवता पूजा ब्रह्मा पूजा देवीनां पूजा संकल्प ब्राह्मणै अहं करिष्ये। ସେ ତା ଉପରେ ତ ଫେର ନଡ଼ିଆ ରହିବ ଆଉ ତା ପୃଥିବୀ ପୃଥିବୀ ମାଂସି ଧାନ୍ୟମସି ଧେନୁ ଦେବା ଧେନୁ ଯଜ୍ଞ ଧେନୁ ଯଜ୍ଞପତି ଆଜି ପୟସ୍ୱତି ପୁନର୍ମା ବିଶ୍ୱତାଦ୍ରୋହୀ ବରୁଣଶ୍ଚୋତ୍ତମର୍ମଚି ବରୁଣ ସରୁତ ସଦର୍ମଚି ବରୁଣ ସରୁତ ସଦର୍ମାସିଦ ବରୁଣାୟ ଅତ୍ରାଗଚ୍ଛ ଅତ୍ରାଧିଷ୍ଠାनं କୁରୁ। ଓಂ ନମଃ ପନ୍ନାୟ ଚ ପନ୍ନ ସଦାୟ ଚ ନମଃ ଉଗ୍ରମାଣାୟ ଚାଭିଘ୍ନତେ ଚ ନମଃ ଆକିଦ୍ୟତେ ଚ ପ୍ରସିଦ୍ଧତେ ଚ ନମଃ ଶୁକ୍ରଭ୍ୟୋ ଧନୁଷ୍କଭ୍ୟଶ୍ଚ ନମଃ କିରିକେଭ୍ୟୋ ଦେବାଙ୍ଗ ହୃଦୟେଭ୍ୟୋ ନମଃ ଐତଭ୍ୟ। ଓಂ ଯଦସ୍ୱାୟ ବାସ ଉପତୃଣ୍ୟଂ ଚ ଦିବାସ ଜାୟିରଣ୍ୟସି ମନ୍ଦାରମର୍ବନ୍ଦଂ ପରିସମ୍ପ୍ରିୟା ଦେବସ୍ମାୟ ମଞ୍ଚି ପୁନ୍ନାଦର୍ପି ପରାପତ ସୁବର୍ଣ୍ଣ ପୁନରାପତ ବୈଷ୍ଣବ କିଣାବହାଇ ସମୁଦ୍ର ଶତକ୍ରତୁ ଯା ଫଳିନି ଯା ଫଳା ପୁଷ୍ପା ଚ ପୁଷ୍ପିନୀ ବୃହସ୍ପତି ପ୍ରସୂତାनुमुचत्वासः। ଓಂ କଳସସ୍ୟ ମୁଖେ ରୁଦ୍ରକଣ୍ଠେ ବିଷ୍ଣୁ ପ୍ରକଟିତ ଧୋଷୈବତିतो ବ୍ରହ୍ମା ମଧ୍ୟ ମାତୃଗଣା କୁକ୍ଷौ ଚ ସାଗରା ସପ୍ତା। ଓಂ ଗଣନାପ୍ତାଂ ଗଣପତି ହବାମହେ ପତି ହବାମହେ ନିଧିନାତ୍ମାଂ ନିଧିପତି ହବାମହେ ବସो ମମ ଧର୍ମାଚିତ ବରୁଣାୟ ଆକୃଷ୍ଟେନ ରହସା ବର୍ତ୍ତମାନ ନିବେଶୟନ୍ନମୃतं ମର୍ତ୍ତञ्चं हिरण्येन सवितालोकेन देवो जाति भुवनान् पचनादित्यादि नवग्रहेभ्यो आवाहयामि उत्तरांशम्। ओं त्रतारमिन्द्रं बवितारमिन्द्रं हवे हवेषु हवसूरमिन्द्रं भयामि सग्रं पुरोहितमिन्द्रं स्वस्त्रमगवदत्मन्द्रं जय दशव्यपालेभ्यो आवाहयामि। चकृतवदामि ग्रामदेवता आवाहयामि अत्र आगच्छामि। ॐ त्रं तद विष्णु परं पद सदा पश्यन्ति सूरय दिविवं चक्षुरागतं विष्णवेन जगन्नाथ बलभद्र सुभद्रा आवाहयामि अत्र आगच्छामि। ओं त्र्यम्बकं यजामहे सुगन्धि पुष्टिवर्धन उर्वारुकं योन्धनात् महेश्वराय आवाहयामि अत्र आगच्छामि। ओं अम्बाम्बिके अम्बालिके नमानयस्ति कश्चन स्वसुत सुख सुभद्रिके कम्पलवासिनी दुर्गा वै आवाहयामि अत्र आगच्छामि। ओं वास्तुस्पदे प्रतिजानि स्पन्तवेस्मानभिमो भवान् तस्ते महे प्रतितन्नु ओं अनन्त वासुकिश्चैव तक्षकर्कोटको तथा शङ्खा कुलिकपद्मश्च महापद्म तथैव च अष्टकुला नाक नाकपत्नीभ्यो आवाहयामि अत्र आगच्छ। ओं ब्रह्मान् ब्रह्मणो ब्रह्मवर्चसि जायत महाराष्ट्रे माजन्यकृत सुरैः च ज्योतिर्व्याधिजायतङ्गुरितादि सतु ब्रह्मणे आवाहयामि अत्र आगच्छ। घटस्थ सर्वादेवादेवीभ्यो आं ह्रीं क्रूं जं रं ळं बं सं सं हं लं क्षं स्वं स य इव य स्थित सर्वेन्द्राणि वाङ्मनसु पशुषु प्रदीतो देवानभिष्टो मुनया वितत्यात्मं सोमा घृतवान् स्वगच्छ सूर्यो जजमानाय विन्द। ओं अस्य प्राण प्रतिसन्तोऽस्य प्राण चलन्तु दस्य देवत्वमुत्साहो इमामहेति च कश्चन। ओं मनोज्योति जुषतामज्जस्य बृहस्पते जज्ञमिमोज्जुत बृहस्पते जज्ञारिष्टनं जज्ञ अरिष्टजज्ञं सही मङ्गलातु विश्वदेवा सहित महादेव तुमा प्रतिष्ठा ये ମାନେ ରକ୍ଷେ। ଓଁ ଆତ୍ରୟୀ ଭାରତୀ ଗଙ୍ଗା ଯମୁନା ଚ ସରସ୍ୱତୀ ଭୋଗବତୀ କିନି ତଥା ସର୍ବା ସୁମନସୋତ୍ତା ଭୃଙ୍ଗାयै ସ୍ନାପୟन्तु ते। ओं गन्धद्वारां धुराधस्स नित्यपुष्पाकरीश्विनी ईश्वरी सर्वभूतानां स्वाమి गन्धावहे श्रियं। गन्धद्वारां धुराधस्स नित्यपुष्पाकरीश्विनी ईश्वरी सर्वभूतानां स्वाమి ଗନ୍ଧାବହେ ଶ୍ରିୟಂ। ଟିକେ ଚନ୍ଦନ ସେଠି ଟିକେ ଲଗେଇ ଦିଅ, ଏଥର ଟିକେ ଟିକେ ଲଗେଇ ଦେଇକି ଦେଇଦିଅ। ହଁ, ଅଛି, ଆହୁରି ଚନ୍ଦନ ଅଛି। ଓಂ ସିନ୍ଦୁରିବା ପ୍ରାର୍ଥନେଷୁ ହଣାସୁ ବା ପ୍ରମେୟ ପତୟନ୍ତି ଭାବ ଚୋନ ବାଜି କାଷ୍ଟା ଭିନ୍ଦନ ମହି ପିଣ୍ଡମାନ ଦେଇଦିଅ। ସିନ୍ଦୁର ଅଛି ଆଉ ସବୁଆଡ଼େ ଟିକେ ଲଗେଇ ଦିଅ। ଶ୍ରୀଅଷ୍ଟ ଦେ ଲକ୍ଷ୍ମୀଶ୍ଚ ପତ୍ନ୍ୟା ଦେଇଦିଅ, ପାଦ ପାଖରୁ ଦେଇଦିଅ। ইয়ে হয় না। ব্যতীত আর কিছু হবে না। ভাবে পুনঃ কুশত্রয়ং সহজবাঙ্গুষ্টং প্রথম কুশত্রয়েণ পরিসমুজ্য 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 ওম গোময়োদকেন উপলিপ্য উপলিপ্য অনামিকা অঙ্গুষ্ঠাভ্যাং মৃত্তিকা উদ্ধৃত্য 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 আসাদিত জলেন অভুক্ষা অভুক্ষাগ্নি পঞ্চভূ সংস্কারেণ ଅଗ୍ନି ସ୍ଥାପନ। ଏଇଠି କ'ଣ ଦିଆସିଟା ଥିଲା ଦେଖଣା ଅଛି ନା ନହେଲେ ଦିଆସିଲଟା। वेदाय नमः, यजुर्वेद वेदाय नमः। ও স্যাত হরে দেবী নারায়ণী নমস্তু ভূমি সংস্থিতা। ব্যাস, উপরে বসা ইয়ে ব্যাস ହେଲା। ମୋ ହାତକୁ ଦିଅ ସେଇ ପତାକାଟା, ଇଏଟା ଦେଇ।